Shri Gurubhyo Namaha. I wish you all happy Adi Shankaracharya Jayanti. On this occasion, I blessed with powerful chant of Jagadguru Stavaha. Srimad Jagadguru Shankara Bhagavat Pujya Padacharya Stavaha. मुदाकरेण पुस्तकं दधानमीशरूपिणं तथा परेण मुद्रिकां नमत्तमो विनाशिनी कुसुम्भवाससावृतं विभूतिभासिपालकं नताघनाशनिरतं नमामि शङ्करं गुरुम्। पराशरात्मजप्रियं पवित्रितक्षमातलं पुराणसारवेदिनं सनन्दनादिसेवितं प्रसन्नवक्त्रपङ्कजं प्रपन्नलोकरक्षकं प्रकाशिताद्वितीयतत्त्वमाश्रयामि देशिकम्। सुधांशुशेखरार्चकं सुधीन्द्रसेव्यपादुकं सुतादिमोहनाशकं सुशान्तिदान्तिदायकं समस्तवेदपारगं सहस्रसूर्यभासुरं समाहिताखिलेन्द्रियं सदा भजामि शङ्करम्। यमीन्द्रचक्रवर्तिनं यमादियोगवेदिनं यथार्थतत्त्वबोधकं यमान्तकात्मचार्चकं यमेव मुक्तिकाक्षया समाश्रयन्ति सज्जनाः नमाम्यहं सदा गुरुं तमेव शङ्कराभिधम्। स्वबाल्य एव निर्भरं य आत्मनो दयालुतां दरिद्रविप्रमन्दिरे सुवर्णवृष्टिमानयन् प्रदर्श्य विस्मयाम्बुदौन्यमज्जयत्समाञ्जनान् स एव शङ्करः सदा जगद्गुरुर्गतिर्मम। यदीयपुण्यजन्मना प्रसिद्धिमापकालटी यदीयशिष्यतां व्रजन् सतोटपोऽपि प्रप्रथे य एव सर्वदेहिनां विमुक्तिमार्गदर्शको नराकृतिं सदाशिवं तमाश्रयामि सद्गुरुम्। सनातनस्य वर्त्मनः सदैव पालनाय यः चतुर्दिशासु सन्मठान् चकार लोकविश्रुतान् विभाण्डकात्मजाश्रमादिषु स्थलेषु पावनान् तमेव लोकशङ्करं नमामि शङ्करं गुरुम्। यदीयहस्तवारिजातसुप्रतिष्ठिता सती प्रसिद्धशृङ्गभोदरे सदा प्रशान्तिभासुरे स्वभक्तपालनं व्रता विराजते हि शारदा स शङ्करः कृपानिधिः करोतु मामनेनसम्। इमं स्तवं जगद्गुरोर्गुणानुवर्णनात्मकं समादरेण यः पठेदनन्यभक्तिसंयुतः समाप्नुयात् समीहितं मनोरथं नरोचिरात् दयानिधे स शङ्करस्य सद्गुरोः प्रसादतः दयानिधे स शङ्करस्य सद्गुरोः प्रसादतः। श्रीमज्जगद्गुरु शङ्करा भगवत्पूज्यपादाचार्यस्तवः सम्पूर्णम्। Shri Gurubhyo Namaha.